व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य पञ्चमाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। तत्रापि तस्य भावस्ततलौ इति सूत्रस्य व्याख्यानं साम्प्रतं क्रियमाणं वर्तते। पूर्वदिने तत्र तावत् तस्य भावस्ततलौ इत्यस्य व्याख्यानावसरे भाष्यकारः यत् प्रतिपादितवान् अपि च कुत एतौ अपि अत्र अभ्यन्तरौ न पुनः पूर्वौ वा स्यात् परौ वा। अत्र विचारः यः चलति तस्य मुख्यं तात्पर्यम् इत्थं वर्तते यत् अपवाद समावेशात् अत्र एतेषां स्वरूपं सिद्ध्यति, अर्थात् इम्नच् प्रभृतिभिः अपवादैः समावेशः भवति एषां सामान्यसूत्राणां। यथा पूर्वदिने अस्माभिः कथितम् आसीत् यत् सूत्रं किमपि प्रकृतिविशेषम् आदाय प्रत्ययादिकं विदधाति तत्सूत्रं विशेषसूत्रं भवति। यच्च सूत्रं सामान्येनैव तत्तद्विभक्त्यन्तम् उद्दिश्य प्रत्ययस्य विधानं विदधाति तत्सूत्रं सामान्यसूत्रं भवति। यथा अत्र यानि यानि सूत्राणि यत्र सन्ति तेषु सूत्रेषु विषये यदा वयं पश्यामः तदा एवं भूतानि सूत्राणि सन्ति ये तत्र प्रकृतिविशेषम् उद्दिश्य विधानं कुर्वन्ति। यथा अत्र सूत्रं वर्तते समापनात् स पूर्वात् इति सूत्रम्। एवं विशाखाषाढा दंड मंथ विशाखाषाढात् मंथदण्डयोः एतानि सूत्राणि तत्र विशेषसूत्राणि सन्ति। किन्तु तत्रैव यानि सूत्राणि केवलं सामान्यां प्रकृतिम् उद्दिश्य प्रवर्तन्ते, यथा तत्र तस्यैव तदर्हं तेन तुल्यं क्रिया चेत् वतिः, एवमेव तस्य भावस्तोत्रम् इति सूत्रं वर्तते। तो अत्र अपवादोत्सर्गयोः समानदेशत्वं प्रतिपाद्यते। अतएव अत्र एवमेव उद्वृत्तम् अपवादसमानदेशाः उत्सर्गाः भवन्ति इति परिभाषापि तत्र कथिता वर्तते। तस्यैव अयं विषयः अत्र समागतः। तो अत्र इम्नच् प्रभृतिभिः अपवादैः समावेशः भवति एवं आभ्याम् अपि भविष्यति एवं रूपेण अत्र कल्पितम्। तस्मिन्नेव प्रसंगे भाष्यकारेण प्रतिपादः अपि च कुत एतौ अपि अत्र अभ्यन्तरौ, अर्थात् एतौ त्वतलौ प्रत्ययौ अपि अभ्यन्तरौ भवतः न पुनः पूर्वौ वा स्यातां परौ वा। अतः न पुनः पूर्वौ वा स्यातां परौ वा इति प्रतीकमादाय अत्र
प्रदीपकारः प्रतिपादयति कार्यकाल परिभाषा पक्षेपि प्राग्भवनाद् ये अर्थः तत्र नय स्नयाभ्याम् उपस्थातव्यम् तत्र यदि तावत् भावः इत्यर्थ निर्ज्ञानमात्र एव नयस्नौ उपतिष्ठेते तस्य भावस्तु स्त्रीपुंसां भावे स्नयौ इति तदा अस्मिन् प्रदेशे सन्निधानात् आचत्वा इत्यस्मात् सूत्रात् पूर्वौ नयस्नयौ भवतः न अभ्यन्तरौ। अर्थात यथा पूर्वं प्रतिपादितं वर्तते परिभाषा विषये तत्र पक्षद्वयं भवति यथोद्देशं संज्ञा परिभाषं कार्यकालं संज्ञा परिभाषम् इति नियमः पूर्वं प्रतिपादितः वर्तते। तत्र कार्यकाल परिभाषा पक्षेपि प्राग्भवनात् इत्यस्य तात्पर्य तदेव वर्तते यत् तेन दिव्यत् खनति जयति नये धान्यानां भवने क्षेत्रे इत्यादि इत्यस्मात् प्राक् ये अर्थाः कथिताः तत्र नयस्नाभ्याम् उपस्थातव्यं तेषु अर्थेषु नय प्रत्ययः स्नय प्रत्ययः अनयोरपि उपस्थानम् अत्र करणीयम् इति विचारः अत्र प्रवर्तते। यतोहि नय स्नयौ एतौ प्रत्ययौ यद् भवतः तत् एतौ अपि भावे अर्थे एव भवतः तस्मिन् विषये अत्र सूत्रं वर्तते कथयामि तावत्। तत्र तो तस्मिन् सूत्रे भावे अर्थे एव अनयोः विधानात् तत्र प्रश्नः उत्थापितः भवति। अत्र विषये यतोहि अत्र यह विचारः अत्र समागतः वर्तते तद्विषये अत्र एतत् कथनमस्ति भाष्यदृष्ट्या। तत्र स्त्रीपुंसाभ्यां नयस्नयौ इति सूत्रं वर्तते। स्त्रीपुंसाभ्यां नयस्नयौ यत् एतत् सूत्रमस्ति तत् स्त्री शब्दात् पुंस शब्दात् भावे अर्थे एतौ प्रत्ययौ अत्र भवतः नय प्रत्ययः स्नय प्रत्ययः तेन स्त्रैणं पौंस्नम् इत्यादि एतानि रूपाणि अत्र भवन्ति। तो अत्रैव विषये अयं विचारः प्रवर्तितः यत् प्राभवनात् ये अर्थात् तत्र न स्न्याभ्यामपि उपस्थातव्यम् अर्थात् नय प्रत्यय स्नय प्रत्ययः अपि एते स्युः तत्र यदि तावत् भावे इत्यर्थ निर्ज्ञान मात्रे एव नय स्नय उपतिष्ठेते तत्र यदि तावत् भावे इत्यर्थ निर्ज्ञान मात्रे अर्थात भावे अर्थे एव केवलं तयोः प्रत्यययोः विधानं भवति तर्हि तस्य भावस्त्वतलौ
स्त्री पुंसाभ्यामे नयस्नौ एवं तत्र स्वरूपम स्यात् तेन भावे अर्थे स्त्री शब्दात् पुंस शब्दात् अत्र नय प्रत्यय स्नय प्रत्यय एतो प्रत्यो भवता है। तदा अस्मिन् प्रदेशे अनयोः सन्निधानात् आचत्वात् इत्येतस्मात् सूत्रात् पूर्वौ नय स्नयौ इति प्रत्ययौ भवतः अतः एतौ अभ्यन्तरौ न भवतः। अतस्तु उत्सर्गापवाद विधानोपयोग विज्ञानानन्तरं नयस्नयोः उपसंख्यानं चेत् तर्हि अत्र ब्राह्मणस्त्वः इत्यस्मात् परः न स्नयौ भवतः। ब्राह्मणस्त्वः इत्यस्मात् परौ नय प्रत्ययः स्नय इति हेतु प्रत्ययो भवति तथापि न अभ्यन्तरो। गुणवचन ब्राह्मणे दिव्यः कर्मणि च इत्यत्र प्रकृति विशेष संबद्धस्य कर्मार्थस्य उपादानात् प्रकृत्यन्तरेण तस्य असंबन्धात् कर्मणि नयस्नयोः अनुपस्थानात् अभ्यन्तरत्वम् अनयोः न शङ्कनीयम् इति कैयटः प्रतिपादयति। अत्र एवं तर्हि इति यद् व्याख्यानं वर्तते एवं तर्हि वक्षति आचत्वात् इत्यत्र चकारकरणस्य प्रयोजनं नयस्नाभ्यां समावेशो भवति इत्युक्तं वर्तते। इति विषये अत्र कैयटः कथयति च शब्देन यत्नेन समावेशः शब्दति। अर्थात् यद्यपि तस्य समावेशः नास्ति तत् किन्तु च इति शब्देन यत्नेन समावेशः क्रियते एतच्च तत्रैव व्याख्यायते। तत्रैव इत्यर्थः तत्र स्त्री पुंसाभ्यां नश्नौ इति सूत्रे एव तस्य व्याख्यानं भवति। कैयटः नागेशः अत्र कार्यकाल परिभाषा पक्षेपि इति प्रतीकमादाय कैयटस्य व्याख्यानं करोति। अर्थ निर्ज्ञान मात्रे एव इति पाठे निर्ज्ञानमपि ज्ञानमेव। निर्ज्ञानम् अर्थात् निशेषं ज्ञानम् इति निर्ज्ञानम्। सामान्यतः ज्ञानं वा अर्थात ज्ञानं सामान्यतः ज्ञानं निर्ज्ञानम् इति ज्ञानमेव। अतएव अग्रे विज्ञान इत्युक्तं। विज्ञानं विशिष्ट ज्ञान इत्यर्थकम्। तत्तत् प्रकृत्याद्यपवाद्याकांक्षा निवृत्त्यनन्तरम् अन्यस्मरणस्यावकाशः इति तात्पर्यं नागेशः कथितवान्। अग्रे तावत् अत्र ग्रन्थः वर्तते। तत्र कात्यायनस्य तस्य भाव इत्यभिप्रायादिषु अतिप्रसङ्गः। अत्र तस्य भावः इत्यभिप्रायादिषु अतिप्रसङ्गः स्यात्। अतिप्रसङ्गः नाम अतिव्याप्तिः। तस्य भावः इत्यभिप्रायादिषु अत्र अतिप्रसङ्गः स्यात् अर्थात् अतिव्याप्तिः स्यात्। कथम्? इहापि प्राप्नोति विप्रायो देवदत्तस्य मोदकेषु भोजने। अर्थात् अत्र तस्य भावः भाव इति पदेन अभिप्रायः इत्यपि गृह्यते। भावः अभिप्रायः। भवतः कः भावः, कः अभिप्रायः? अर्थात् अत्र भाव शब्दः अभिप्राय पर्यायत्वेनापि गृह्यते इति धिया अयं विचारः उपस्थापितः यत् तस्य भाव इत्यभिप्रायादिषु अपि यदि प्रसंगः स्यात् इहापि तर्हि प्राप्नोति अभिप्रायः देवदत्तस्य मोदकेषु भोजने। तो ये नो भावः ते नो भावः पुत्राः पुत्रश्चेष्टन्ते। तो ये नो भावः ते नो भावः, तो ये नो भावः ते नो भावः अर्थात् अस्माकं ये अभिप्रायः ते नित्यमेव अस्माकं भवन्ति। ये नो भावः न अस्माकं भावः ते नो भावः ते अस्माकमेव भावः। पुत्रः पुत्रैश्चेष्टन्ते एवं रूपेण। तो अत्र किं स्यात्
किं तात्पर्यम् एतस्य भवति कथम् अत्र प्रसङ्गः अत्र स्यात् इति विषये अत्र कैयटः कथयति अनाश्रित प्रवृत्ति निमित्त विशेषः भाव शब्दवाच्यः अनाश्रित प्रवृत्ति निमित्त विशेषः प्रवृत्ति निमित्त विशेष अर्थात यस्मिन् अर्थे यस्यार्थस्य प्रयोगः सामान्ये न भवति स शब्दः तस्मिन् अर्थे प्रवृत्ति निमित्तत्वेन गृह्यते यथा अत्र अतएव क्वचित् कथितमपि वर्तते व्युत्पत्ति निमित्तम् अन्यत् प्रवृत्ति निमित्तम् अन्यत् यस्मिन् अर्थे तदर्थबोधनाय तस्य सूत्रस्य तस्य शब्दस्य प्रवृत्तिर्भवति सः अर्थः तस्य प्रवृत्ति निमित्तार्थः वर्तते एवं रूपेण अपि क्वचित् दृश्यते सामान्य रूपेण प्रवृत्ति निमित्तं जातिः तदाश्रयः व्यक्तिः इति प्रायः तत्र शास्त्रे निरूपितं वर्तते विशेषतः कारकादि प्रकरणे अत्र ये नो भावः ते नो भावः पुत्रः पुत्रैश्चेष्टन्ते ये नो नो न माने अस्माकं भावः ते न अस्माकमेव भावः यथा पुत्राः पुत्रैश्चेष्टन्ते एवं रूपेण अस्माकं ये अभिप्रायः ते नित्यमेव अस्माकं भवन्ति अत्र भाव इति पदेन भवन्ति इति भावः भवन्ति उत्पद्यन्ते इति भावः अर्थात् चेष्टाः एवं रूपेण अत्र भवतश्चेति वक्तव्यम् इति अत्र इति कर्तरि अत्र ण प्रत्ययः वर्तते भवन्ति इति भावः इत्यत्र भवतश्चेति वक्तव्यं भवन्ति इति भावः कः प्रत्ययः ण प्रत्ययः केन भवतश्चेति वक्तव्यम् इति वार्तिकेन एवं अग्रे तावत् वार्तिकं वर्तते सिद्धं तु यस्य गुणस्य भावात् द्रव्ये शब्दनिवेशात् तदभिधाने त्वतलो तत्र कथयति सिद्धमेतत् एतत् सिद्धं वर्तते कथं सिद्धं वर्तते यस्य गुणस्य भावात् द्रव्ये शब्दनिवेशः यस्य गुणस्य गुणवाचकस्य शब्दस्य भावात् तदर्थस्य प्रतिपादनात् द्रव्ये शब्दनिवेशः द्रव्ये शब्द अर्थात द्रव्ये तत्र शब्दस्य प्रयोगः भवति तदभिधाने तादृश द्रव्याभिधाने तस्य शब्दस्य प्रयोगश्चेत् तस्मिन् गुणे वक्तव्ये प्रत्ययेन भवितव्यं तदा तस्य गुणस्य यदा कथनं भवति तत्र भावः गुणत्वेन तत्र गुणत्वेन भावः प्रतीयते यथा शुक्लस्य भावः शुक्लत्वं शुक्ल शब्दः यद्यपि गुणवाची वर्तते किंतु शुक्लः वस्त्रः शुक्लः पटः इति प्रयोगे अत्र शुक्लस्य शुक्लगुणस्य भावः शुक्लत्वं वर्तते तो एवं रूपेण तत्र प्रयोगः भवति न च अभिप्रायादीनां भावात् द्रव्ये देवदत्त शब्दो वर्तते तत्र भावाभिप्रायादीनां भावात् द्रव्ये देवदत्त शब्दस्य प्रयोगः न दृश्यते किंतु गुणवाचकस्य शब्दस्य द्रव्ये तत्र प्रयोगः दृश्यते तदा तस्मात् तत्र त्वतलौ प्रत्ययौ भवतः इति तात्पर्यं वर्तते यथा अस्माभिः उक्तं शुक्लशब्दः शुक्लः पटः इत्यत्र शुक्लशब्दः शुक्लगुणस्य वाचकः नास्ति अपितु शुक्लपटस्य वाचकः वर्तते इति कृत्वा तत्र शुक्लस्य भावः गुणः शुक्लत्वम् एव रूपेण अत्र वक्तुं शक्यते अतएव अत्र कैयटः प्रतिपादयति गुणशब्देन यावान् कश्चित् पराश्रयः भेदकः जात्यादिः अर्थः स सर्व एव इह गृह्यते यस्य तत्र यस्य भावात् इत्येतौ उच्यमाने पुत्रस्य भावात् पितरि पितृशब्दस्य प्रवर्तनात् पितृत्वम् एवं पुत्रे भाव प्रत्ययः स्यात् पुत्रत्वम् इति पितरि तो इति गुणग्रहणम् अत्र कृतं वर्तते भावात् अर्थात् विद्यमानत्वात् यस्य गुणस्य भावात् विद्यमानत्वात् द्रव्य शब्देन विशेषभूतः सत्वभावः पन्नः अर्थः उच्यते द्रव्य शब्देन किमुच्यते विशेषभूतः सत्वभावः पन्नः अर्थः उच्यते तस्मिन् द्रव्ये शब्द निवेशः अर्थात् गुणवाचक शब्दस्य यदा द्रव्यवाचकत्वेन प्रयोगः भवति तदा
तस्मिन् विषये शब्दस्य प्रवृत्तिर्यस्य गुणस्य शब्देन वाच्यत्वस्य वाच्यस्य अवाच्यस्य वा भावात् स त्वतलाभिधेयः इत्यर्थः। तत्र ये रूपादयः शब्दाः गुणमात्रवृत्तयः तेभ्यः गुणसमवायिनी सामान्य भाव प्रत्ययः यथा रूपत्वं नाम रूपत्वजातिः। ये तु शुक्लादयः गुणगुणिवृत्तयः गुणगुणिनोः अभेदोपचारात् मतुलोपाद्वा मतुलोपाद्वा इति कृत्वा शुक्लः अस्ति अस्मिन् इति शुक्लः अर्षादिभ्यो अच् इति अच् प्रत्ययान्तः अथवा मतु प्रत्ययस्य कुत्रचित् लोपः तेभ्यः गुणवृत्तेभ्यः गुणसमवायिनी सामान्य भाव प्रत्ययः अर्थात् गुणसमवायिनी द्रव्ये द्रव्यवाचकत्वेन तत्र भाव प्रत्ययः भवति। गुणवृत्तिभ्यस्तु गुणे भवति। अणुमहद्दीर्घादयः नित्यं परिमाणिनि वर्तन्ते न तु परिमाणमात्रे परिमाणमात्रे न सन्ति अपि परिमाणिनि वर्तन्ते। अतः तत्र तेभ्यः परिमाणे गुणे भाव प्रत्ययः गुणे तत्र परिमाण विषये भाव प्रत्ययः भवति। षत्वं णत्वम् इति भिन्न वर्ण व्यति समवेते सामान्य विषये विशेषे प्रत्ययः भवति सत्वणत् इति विषये। गवादया यदा जाति मात्र वाचिनः तदा तेभ्यः शब्द स्वरूपे प्रत्ययः तथा ही अर्थे जातौ शब्द स्वरूपम अध्यस्यते यथा गो शब्द एव स एव अर्थः। तो अर्थे जातौ शब्दः शब्द स्वरूपम अध्यास्यते तेन तस्य तत्र तथा अर्थः भवति तथा शब्द स्वरूपे तत्र प्रवृत्ति निमित्तं नान्यत्। द्रव्यवाचिभ्यः गवादिभ्यः जातौ प्रत्ययः भवति गोत्वं नाम गोत्वजातिः एवं रूपेण भवति। समासकृतद्धितास्तु यद्यपि केवलं सम्बन्धं न अभिदधति तथापि सम्बन्धिनि वर्तमानः सम्बन्धं प्रवृत्ति निमित्तम् अपेक्षन्ते इति तेभ्यः सम्बन्धे भाव प्रत्ययः भवति। तथा च राजपुरुषत्वम् इत्यत्र यदा राजपुरुषम् इत्युच्यते तदा कः सम्बन्धः ज्ञायते तत्र कः भावः ज्ञायते तदा उच्यते राजपुरुषत्वं नाम स्वस्वामी भावः प्रतीयते। तत्र तो पाचकत्वम् इत्यत्र क्रियाकारक संबंधः अत्र प्रतीयते। औपगवत्वम् इत्यत्र अपत्यापत्यत्ववत् संबंधः प्रतीयते। तो एवं भाव प्रत्ययेन कुत्र कुत्र भाव प्रत्ययेन कस्य कस्य अर्थस्य परिज्ञान भवति इति अत्र सम्यक्तया कैयटः अत्र प्रतिपादितवान्। अत्र केचन तत्र भिन्नतया अपि व्याख्यानं कुर्वन्ति यतोहि अयं विषयः अतीव तत्र गभीरः वर्तते यस्य प्रतिपादनं सम्यक्तया अत्र कैयटेन अथ च नागेशभट्टेन अत्र विहितम्। अतः अयं विषयः तत्र शीघ्रतया प्रतिपादनस्य नास्ति अपितु सम्यक्तया धैर्यतया एतस्य प्रतिपादनम् आवश्यकं वर्तते। अतएव अत्र कथम् अत्र यदेव पाचकत्वम् इति यद्यपि पाचकत्वम् इति कृत्वा अत्र पाचकस्य भावः तो पाचकस्य भावः कीदृशः स्यात् सः पाचन क्रियां करोति इति कृत्वा क्रिया संपादकत्वं पाचके व्यक्तिविशेषे अतः तत्र कारक व्यक्तिविशेषे कारकत्वं क्रियायां क्रियात्वम् इति कृत्वा अत्र सम्बन्धः कः स्यात् क्रियाकारक भाव सम्बन्धः अत्र भवति तेन पाचकत्वानां क्रियाकारक भाव सम्बन्धः। एवं औपगवत्वम् उपगोरपत्यम् तो उपगोरपत्यम् इत्यत्र कः सम्बन्धः तत्र उपगुः अत्र अपत्यवद् वर्तते अपत्यं च कश्चन व्यक्तिविशेषः देवदत्तादिः तर्हि तत्र अपत्यपत्यवद् भाव सम्बन्धः तत्र औपगवत्वम् इत्यनेन प्रतीयते। एवमेव केचन तत्र भिन्नता अपि वदन्ति। अत्र नागेशभट्टः यत् कैयटेन अत्र प्रतिपादितं समासकृतद्धितास्तु यद्यपि केवलं सम्बन्धं नाभिदधाति तथापि सम्बन्धिनि वर्तमानः सम्बन्धः प्रवृत्तिनिमित्तम् अपेक्षन्ते इति तेभ्यः सम्बन्धे भाव प्रत्ययः इति कैयटः अत्र प्रतिपादयति। तो अत्रापि कश्चन विचारः वर्तते
नागेशभट्टस्यापि। नागेशभट्टः अत्र किं प्रतिपादयति? स कथयति अत्र यत् जाति गुण प्रवृत्ति निमित्तक शब्देषु यथा केवले जाति गुणौ वाच्ये आश्रयस्य तु अपेक्षादिना लाभः तथा न अत्र। सामान्य शब्दाः ये सन्ति, ये जातिवाचकाः गुणवाचकाः। तो एवं जाति गुण प्रवृत्ति निमित्तक शब्देषु अर्थात् जो नित्यं जातिवाचिनः अथवा गुणवाचिनः शब्दाः सन्ति, तत्र केवलं तेषां वाच्यं किं भवति? जातिवाचकस्य जातिः वाच्या भवति, गुणवाचकस्य तत्र गुणः तत्र वाच्यः भवति। अस्याम् अवस्थायां जातेः केवलं जातेः कुत्रापि उपस्थानाभावात् केवलं गुणस्य कुत्रापि तत्र उपस्थानाभावात् आश्रयस्य आक्षेपेण ज्ञानं क्रियते। अतः आश्रयस्तु आक्षेपादिना लाभः तथा अत्र न भवति। कुत्र? समासकृत्य तद्धितासु। अतः केवले अत्र संबंधं न अभिधाति, अपितु संबंधिन वर्तमानाः संबंधं प्रवृत्ति निमित्तम् अपेक्षन्ते यत् कैयटामाः तत्र प्रतिपादयति। अत्र संबंधं प्रवृत्ति निमित्तम् अर्थात् आश्रयस्य आक्षेपादिना यः लाभः तथा अत्र न भवति। संबध्यना लिंगित संबंध मानाभावात्। किमिति तात्पर्य तस्य? अर्थात् केवलं संबंधस्य प्रतीतिः न भवति, संबंध्या लिंगित एव संबंधस्य प्रतीतिः भवति। संबंध्याना लिंगित संबंधस्य प्रतीतिः न भवति। अर्थात संबंध संबंधिनम आश्रित्य एव प्रतीयते, भिन्नतया तस्य प्रतीतिर्न भवति। यथा गुणस्य तदाश्रयत्वेन प्रतीतिर्भवति, जातेः तदाश्रयत्वेन प्रतीतिर्भवति। गोत्वं जातिः, तर्हि तत्र गाः दृष्ट्वैव गोत्वजातेः लाभः, मनुष्यान् दृष्ट्वैव मनुष्यत्वजाते लाभः। एवमेव तत्र शुक्लं पटं दृष्ट्वैव शुक्लगुणस्य लाभः भवति। पृथक्तया शुक्लगुणस्य लाभः न भवितुम् अर्हति, रक्तगुणस्य लाभः न भवति, पीतगुणस्य लाभः न भवति। संबंधं संबंधिनम् आश्रित्यैव। अतएव अत्र यः संबंधः कश्चन वर्तते, आश्रयाश्रयी भाव संबंधः, स्वस्वामी भाव संबंधः, क्रियाकारक भाव संबंधः, एते सर्वेपि संबंधः संबंध्या लिंगिताः एव प्रतीयन्ते। संबंधना लिंगिताः एते न तत्र प्रतीयन्ते कुत्रापि इति कथनस्य नागेशभट्टस्य आशयः। अतएव नागेशभट्टः कथयति अत्र संबंधना लिंगित संबंध माना भावात् इति कैयट तात्पर्यं भवति। यत् कैयटः यद्यपि केवलं संबंधं नापि तथापि संबंधिनि वर्तमानाः संबंधं प्रवृत्ति निमित्तम् अपेक्षन्ते इति कैयटः यतः तत्र अत्र कथयति संबंधं प्रवृत्ति निमित्तं राजसंबंध ज्ञानादेव पुरुषे राजपुरुषपद प्रवृत्तिः इति प्रवृत्तस्य प्रवृत्ति निमित्तत्वं। कथं प्रवृत्ति निमित्तं संबंधं प्रवृत्ति निमित्तं भवति? राजसंबंध ज्ञानादेव पुरुषे राजपुरुषपद प्रवृत्तिः भवति। अतः राजसंबंधी पुरुषे राजपुरुषपदस्य प्रवृत्तिः भवति इति कृत्वा राजपुरुषः राजपुरुषशब्दस्य प्रवृत्ति निमित्तं भवति। एवं नामवाच्य क्रियया भेदस्यैव प्रतीतेः तत्र संबंध ज्ञानादेव शब्दस्य प्रवृत्तिः भवति। एवं जाति गुणयोस्तु स्वरूप ज्ञानादेव तत्र प्रवृत्तिः भवति।
यदा तत्र गोस्वरूपं ज्ञात्वा गोत्वजातेः ज्ञानं भवति। एवं शुक्लादीनि द्रव्याणि दृष्ट्वैव तत्र शुक्लादि नाम अत्र प्रतीति भवति। तो जाति गुणयोस्तु स्वरूप ज्ञानादेव प्रतीति भवति। अत्र क्रियाकारक भाव संबंधः कीदृशः क्रियाकारक भाव संबंधः? तो कर्तृत्वादि रूपः, क्वचित् कर्तृत्व रूपः, क्वचित् कर्मत्व रूपः, क्वचित् क्रियारूप इव वर्तते, क्वचित् करणत्व रूपः, क्वचित् संप्रदानाय रूप संप्रदानत्व रूपः। एवं क्रियाकारक भाव संबंधः तत्र प्रतीयते इत्यर्थः। पाचक पदम पाक संबद्ध कर्तरि शक्तम, अत्र पाचक पदम पाक संबद्ध कर्तरि शक्तम इति शक्तिग्रहात् कृत्सु एकार्थी भावांगीकारात् न चैषाम क्रिया प्रवृत्ति निमित्तकत्व व्यवहारानापत्ति ही। क्रिया संबद्ध प्रवृत्ति निमित्तक इत्येव तदर्थ इति नागेशस्य कथनं तस्य तात्पर्यं किम् अस्ति? अर्थात् अत्र पाचकः इत्युच्यमाने पाकक्रिया संबद्धकर्ता इत्यर्थ प्रतीतिः भवति। अतः अत्र पाचक पदं पाक संबद्ध कर्तरि एव शक्तं भवति। तादृश एव शक्तिग्रहः जायते। तो शक्तिग्रहात् कृत्सु एकार्थी भावः अंगीक्रियते। एकार्थी भावः अतएव तत्र वैयाकरणाः पंचसु वृत्तिषु एकार्थी भावम् अंगीकुर्वन्ति। कृत्तद्धि सनाद्यन्त धातुरूपाः पंचवृत्तयः। अत्रापि केचन कृत्तद्धित समास विषय तो अंगीकुर्वन्ति, किंतु सनाद्यंत विषय एक शेष विषय एक शेषस्तु समासस्य तत्रापि बहुतुं शक्यते, किन्तु सनाद्यंत धातुरूप विषय कथं शक्ति गृहीता स्यात् इति विषये बहुचिन्तनं वर्तते। अनेके विद्वांसः अत्र चिन्तितवन्तः, किन्तु अत्र सः विषयः भिन्नः इति कृत्वा नोच्यते अस्माभिः। कदाचित् यस्मिन् विषये एव तत्र विचारः उपस्थापितः स्यात्। अस्तु तावत्। अत्र नागेशः वदति यत् न चैषां क्रिया प्रवृत्ति निमित्तकत्व व्यवहारानापत्तिः न च येषां, यथा अत्र एवं उच्यते पाचक पदम पाक संबंध कर्तरि शक्तं शक्तिग्रहात् कृत्सु एकार्थी भावांगीकारात् एतादृशार्थः प्रतीयते। तर्हि यदा क्रिया संबद्ध कारकं तत्र शक्यं भवति, तर्हि यथा कर्ता तत्र प्रवृत्ति निमित्तत्वेन गृहीता तथा क्रियापि प्रवृत्ति निमित्तत्वेन गृहीता स्यात्। फलतः अत्र क्रिया प्रवृत्ति निमित्तक व्यवहारस्यापि आपत्तिः स्यात्। तदा उच्यते क्रिया संबंध प्रवृत्ति निमित्तक एव इत्येव तदर्थात्। अर्थात् पाचक इत्यस्य केवलं क्रिया इति अर्थः, अर्थात् पाचक इति पदस्य क्रियायां कर्तरि वा खण्डशः शक्ति एवं नास्ति, अपितु पाचक इति पदस्य क्रिया संबद्ध कर्तरि शक्ति वर्तते। एकार्थी भाव स्वीकारात्। तो क्रियायां तत्संबद्ध कर्तरि च इति भिन्ना भिन्ना शक्तिर्नास्ति, किन्तु एकैव शक्ति। सा च शक्ति कुत्र वर्तते? क्रिया संबद्ध कर्तरि वर्तते। एकार्थी भाव रूपा अत्र शक्ति भवति। अतः अत्र न दोषः इति अत्र प्रतिपादितवान् नागेशः। क्रिया संबंध प्रवृत्ति निमित्तक एव इति तदर्थः। क्रियापदञ्च संबंध प्रवृत्ति निमित्तक शब्द मात्रोपलक्षणम्। अत्र क्रियापदं संबंध प्रवृत्ति निमित्तक शब्द मात्रोपलक्षणं भवति।
यतो हि चतुष्टयी शब्दानां प्रवृत्ति इति भगवता भाष्यकारेण उक्तं वर्तते। तत्र जाति शब्दाः, क्रिया शब्दाः एवं रूपेण तत्र उक्तं वर्तते भाष्यग्रन्थे अश्वसान्निके। तो तत्र अतः अत्र तस्य हानिर्न भवति। नागेश भट्टः अत्र यत् प्रतिपादितवान् भाष्ये, तर्हि अत्र किमपि भिन्नं मतं नास्ति तस्य। कैयटमतस्यैव अत्र सम्यक्तया उद्घाटनमेव कृतं नागेशभट्टेन। अत्र केचित् इति पदेन कस्यचित् अन्यस्य विदुषः मतमत्र उपस्थापयति। कैयटः कथयति केचित् औपगवत्वम् इति अपत्यप्रत्ययान्तात् भावप्रत्ययस्य जातिम् अभिधेयाम् इच्छन्ति तन्मते अर्थान्तरवृत्तिः तद्धितः उदाहार्यः। अर्थात ये एवं भूताः सन्ति औपगवत्वम् अर्थात औपगव शब्दात् यदा अत्र भाव प्रत्ययः त्व इति तल इति वा क्रियते, तर्हि पूर्वं कैयटस्तु कथितवान् औपगवत्वम् इत्यस्य अर्थः भवति अपत्यापत्यवत् सम्बन्धः। किन्तु अयं कश्चन विद्वान् कथयति औपगवत्वं नाम अपत्यप्रत्ययान्ताद् भावप्रत्ययस्य जातिः अत्र जातिः औपगत्व नाम औपगत्व जातिः। तो जातिम् अभिधेयम् इच्छन्ति अभिधेयाम् इच्छन्ति तन्मते अत्र तद्धितः अर्थान्तरवृत्तिः भवति। तो तन्मते अर्थान्तरवृत्तिः तद्धितः उदाहार्यः कश्चन अन्यः तद्धितः उदाहार्यः। उक्तं च समासकृत तद्धिते सम्बन्धाभिधानस्य रूढ्यभिन्न रूपाभ्यभिचरित सम्बन्धेभ्यः। अत्र एतत् कथितं वर्तते समासकृत तद्धितेषु सम्बन्धाभिधानं यद्भवति तत्र रूढ्यभिन्न रूपाभ्यभिचरित सम्बन्धेभ्यः। रूढ्यभिन्न अर्थात रूढ़ी यत्र यस्मिन् अर्थे रूढ़ी तस्मात् अभिन्न यद रूपम तस् रूपम यह संबंधः न व्यभिचरित अर्थात अव्यभिचरितः संबंधः अत्र गृह्यते। यथा इसी एवं रूपेण कृत्स्वपि कृदन्तेषु यथा कुंभकारत्वं हस्तित्वम् अत्र अभिन्न रूपाः के सन्ति शुक्लादयः। तत्र मतु लुकि विज्ञायमाने यद्यपि तद्धितान्ताः तथापि तेभ्यः भाव प्रत्ययः गुणः एव भवति। गुणे एव भवति क्षमता भाव प्रत्ययः गुणे एव भवति न तु सम्बन्धे। यथा शुक्लः पटः इत्यत्र यः शुक्ल शब्दः अतः शुक्ल गुण विशिष्ट पटस्य बोधकः वर्तते। अतः तत्र यदा त्व प्रत्ययः शुक्लत्वम् इत्युक्ते शुक्लगुणः शुक्ले शुक्लत्वम् अर्थात शुक्ले पटे शुक्लत्वगुणः शुक्लगुणः एव रूपेण तस्य अर्थः भवति। तस्य गुणस्य कथनं तत्र करोति न त्वप्रत्ययः सैव भाव प्रत्ययः। अत एव तत्र उक्तं प्रकृतिजन्य बोधे प्रकारीभूतः भावः। प्रकृतिजन्यः यः बोधः तत्र प्रकारीभूतः यः भावः प्रकारीभूतः यः भवति तत्र भावः भवति। तत् प्रकारीभूताः के भवन्ति जातिः भवति गुणः भवति क्रिया भवति सम्बन्धः भवति। तेव रूपेण जातिः गुणः सम्बन्धः अतः अच्छेदकता एतेषामेव ग्रहणं भवति इति कथनस्य तात्पर्यं वर्तते। तो प्रकारीभूतः भावः यः तत्र प्रतीयते स एव त्वतलादि भाव प्रत्ययार्थः वर्तते। अतएव अत्र अभिन्न रूपाः शुक्लादयः मतु लुपि विज्ञायमाने यद्यपि तद्धितान्ताः तथापि तेभ्यः भाव प्रत्ययः गुणे एव भवति न तु सम्बन्धे। कथम एतादृशः उच्यते गुणगुणिनोः जाति तद्वतोः इव
सह अयम इत्यभिसंबंधेर लोक निरूढ़ेन भेद संबंध से न्यक भावात्। अर्थात अत्र यथा गुण गुणिनोः जाति जातिवतोः यथा अभेदस्य प्रतीतिः भवति तथैव स्वयं इत्यभिसंबंधेन लोक निरूढ़ेन भेद संबंधस्य तत्र न्यग् भावात् तत्र तत्र त्यक्तत्वात् तत्र भेदः त्यज्यते अभेदः एव प्रतीयते इत्यर्थः। अत्र मतुबः लुक् भवति गुणवचनेभ्यो लुक् इति लुक् विधानात् द्वारेणैव अभेदेनैव गुणगुणिनोः अभिधानं न तु भेदं कृत्वा मत्वर्थोत्पत्तिः इत्याख्यायते। अत्र अव्यभिचरित संबंधात् इति विषये अत्र उच्यते। सतः भावः सत्ता, सतः भावः सत्ता इति जातौ एव भाव प्रत्ययः। सतः भावः सत्ता, अत्र सत्ता इत्यत्र कस्य अर्थस्य प्रतीतिः स्यात् उच्यते। अत्र जातौ एव भाव प्रत्ययः वर्तते। सतो भावः सत्ता अर्थात सत्ता जाति नहीं सदवस्तु सत्ता संबंधम व्यभिचरति। अर्थात यः किमपि सद्वस्तु वर्तते तर्हि सत्ता संबंधम न व्यभिचरति कुत्रापि। सत्ता संबंधानपेक्षणात् न संबंधे प्रत्ययः, अर्थात सत्ता संबंध से अनपेक्षणात्, सत्ता संबंध से अपेक्षाम विहाय कश्चन अत्र संबंधः संबंधे प्रत्ययः न भवति। राजपुरुषयोस्तु यः संबंधः तस्य संबंधस्य कदाचित् कत्वात् तदपेक्षा राजपुरुष संबंधः स्वार्थम् अभिधत्ते। यतो हि राजपुरुषयोः यः संबंधः वर्तते सः संबंधः नित्यसंबंधः न कदाचित् कः संबंधः वर्तते। कथमिति चेत् यावत् सः पुरुषः राज्ञः स्वामित्वम् अङ्गीकृतवान् तावदेव सः राजपुरुषः। यदा सः राज्ञः स्वामित्वं तत्र नाङ्गीकरोति अर्थात् तस्य दासभावं त्यजति आत्मानं स्वतन्त्रं विदधाति तर्हि तत्र राजनिरूपित सत्त्वं नास्ति इति कृत्वा राजपुरुष संबंध शक्ति तत्र न भवितुमर्हति। अतएव अत्र उक्तमस्ति राजपुरुषयोस्तु संबंधस्य कदाचित् कत्वात् तदपेक्षा राजपुरुष शब्दः स्वार्थम् अभिधत्ते। केवलं स्वार्थमेव कथयति, कामपि जातिं नैव कथयति। ततः संबंधे प्रत्ययः उक्तः। तत्र संबंधः कथितः तत्र उक्तः वर्तते। तस्मात् सत्सु सर्वेषु पदार्थेषु नित्य समवायिनी शब्द प्रवृत्ति हेतु सत्यैव भाव प्रत्यय वाच्या। अतः सर्वेषु पदार्थेषु ये पदार्थाः वर्तन्ते अखिलेपि तत्र विश्वे, तो सर्वेषु पदार्थेषु सत्सु सर्वेषु पदार्थे नित्य समवायिनी शब्द प्रवृत्ति हेतु का वर्तते सत्यैव वर्तते। अतः भाव प्रत्यय वाच्या तत्र सत्यैव भवति न तु सत्सत्तयोः संबंधः समवायाख्यः स संबंधः न भवति। तत्र धवखदिरत्वम् इति जाति द्वन्द्वात् जाति समुदाये अत्र त्व प्रत्ययः भवति। धवखदिरत्वं नात् धवखदिर समुदायः। धवखदिर यथा धवश्च खदिरश्च अनयोः समाहारः धवखदिरम्। धवखदिरस्य भावः धवखदिरत्वम्। अत्र त्व इति प्रत्ययेन कस्य ज्ञानं भवति? धवखदिरत्व जातेः ज्ञानं न भवति, धर्मस्य ज्ञानं न भवति, अपितु धवखदिर समुदायस्य ज्ञानं भवति। अतः समुदाय प्रत्ययः वर्तते। धवखदिरत्वम् इति जाति द्वन्द्वात् जाति समुदाये अत्र ज्ञानं भवति। एवमेव कुत्वम् इत्यादौ संज्ञा स्वरूपे संज्ञिषु अध्यस्यते प्रत्ययः। कुत्वम् इति कृत्वा कु इति शब्दस्य संज्ञा कुत्र वर्तते? कवर्गे कवर्गस्य कु इति संज्ञा।
चवर्गस्य चु इति संज्ञा तो कुत्वम् इत्युच्यते कवर्गः भवति यथा अत्र चोकुः इत्यनेन कुत्वम् इति वैयाकरणाः तत्र विधानं कुर्वन्ति अत्र चोकुत्वेन कुत्वं जातं तो कुत्वं जाते इति कृत्वा किं कुत्वं कु जातिः जाता वा कुत्व धर्मो वा तत्र जाता एवं नास्ति कुत्वं नाम तत्र कवर्गः सञ्जातः कवर्गस्य विधानम् तत्र आदेशत्वेन जातम् इत्यर्थः तो एवं अत्र विचारः अत्र वर्तते अतः धवखदिरत्न इति जाति द्वन्द्वात् जाति समुदायः तत्र वाच्यः भवत्वपदवाच्यः भवति सैव भावत्वेन उच्यते एवं कुत्वम् इत्यादि संज्ञास्वरूपे संज्ञेषु अध्यस्यते प्रत्ययः अतः तत्र कुत्वम् इत्युक्ते कवर्गस्य प्रतीतिः भवति तत्र अन्ये तु संज्ञा संज्ञी संबंध इत्याहु अन्य कथयन्ति अत्र कुत्वं नाम तत्र कवर्ग कुत्व संबंधः वाच्यवाचक भाव रूपः संज्ञ संज्ञक भाव रूपः स तस्मिन् अत्र अर्थः वर्तते एवमपि केचित् वदन्ति तो एवं अद्यतनीयं यद् व्याख्यानं वर्तते तत् केवलम् एकस्यैव विषयस्य विषये यत् कैयटस्य कथनं वर्तते नागेशभट्टस्य कथनं वर्तते तत्र सम्यक्तया विचारः अत्र समागतः अत्र केचित् इति कथनस्य किं तात्पर्यम् एतद्विषये किं नागेशभट्टस्य तात्पर्यं वर्तते तद्विषये वयम् अपरदिने चिन्तयामः अद्य अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्